श्री गणेश भगवान की जय। ओम भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुं सस्नोभिः शिवे शिमहि देवहितं यदायुः। ओं स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ओं शान्ति शान्ति शान्ति। ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अब त्वं माम् अपभक्तारम् अपश्रोतारम् अपदातारम् अपधातारम् अपानुचानवशिष्यम् अपपश्चातात् अपपुरस्तात् अवोत्तरात् अवदक्षिणात् अवाद्धरात् अवाधरात् सर्वतः मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दितो असि त्वं प्रत्यक्षं ब्रह्मामि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तवत्तो जायते सर्वं जगदिदं तव तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो अनलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्यात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्वः स्वरोमा। गणादिं पूर्वमर्चायं वनादिं तदन्तरम् अनुस्वारः परतरम् अधेन्द्रोल्लसितं तारेण रिद्धम् एतत्तमनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारचान्तरूपं विन्दुरुद्ररूपम् नादः सन्धानं संहिता संधि शेषा गणेशविद्या गणकृषिः निच गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमाङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूपकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्मपरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलम्बोदराय एकदन्ताय विघ्ननाशने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतथर्वशीर्षं योदिते स ब्रह्मभूयाय कल्पते स सर्वं विघ्नैर्वाद्यते स सर्वतः सुखमेधते स पंचमहापापात् प्रमुच्यते। सायं मध्याह्नो दिवसकृतं पापं नाश्यति प्रातरधियानो रात्रि कृतं पापं नाश्यति। सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधियानो अपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षं शिष्याय न देयं यो यदि मोहादास्यति सा पापीयान भवति। सहस्रार्धवर्तनात् यं यं काममदिते तं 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 नेन साध्येत् अनेन गणपतिविषिञ्चितं स वाग्मी भवति। चतुर्थ्याशमनं जपति स विद्यावान् भवति इत्यर्थवर्णवाक्यं ब्रह्मधावरणं विधात् न बिभेति कदाचनेति।
यो दुर्वाङ्करे जति स वै श्रवणोपमो भवति यो लार्जये जति स यशोवान् भवति स मेधावान् भवति यो पूरकसहस्रेण जति स वाञ्छेत फलमाप्नोति यः साध्यं समृद्धयति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् समग्रगृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे मानद्यां प्रतिमासनिधौ वाजरुत्वा सिद्धमन्त्रो भवितः महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद भवति स सर्वविद भवति य एवं वेद इत्युपनिषतः। ॐ शान्ति शान्ति शान्ति। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षवीर्यजत्राः स्थिरैरङ्गैस्तुष्टवागुं सस्नुभिवेशमहि देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। जय गणेश भगवान की।